विद्यालये बालचराणां शिबिरं। सायं सर्वे स्व अनुभवान् श्रावयन्ति। विचित्रः अयं संसारः। केचन महापुरुषाः महात्मागान्धिवत् अहिंसायाः पाठं पाठयन्ति, अन्ये च आणविक अस्त्राणां निर्माणं विधाय जगतः संहारं कर्तुम् इच्छन्ति। वस्तुतः विज्ञानस्य सत्प्रयोगः राष्ट्रस्य कल्याणाय, दुरुपयोगश्च विनाशाय भवति। आम्, दुरुपयोगः तु अभिशापः एव। विदितमस्ति किं युष्माकं यत् प्राचीनकाले अपि आणविक अस्त्राणां मानवेषु प्रयोगः निषिद्धः आसीत्। किं पुरापि एतादृशानि अस्त्राणि आसन् येषां मानवेषु प्रयोगः वर्जितः आसीत्? किमिदं सत्यम्? आश्चर्यम्। प्रत्यक्षं किं प्रमाणम्? राष्ट्रं संरक्ष्यमेव हि अयं पाठः महाभारतात् आधारितः। एतं पठित्वा ज्ञास्यामः।